सुप्रभातम्, अहम् डॉक्टर रवींद्र शतपथी भुवनेश्वरा मुरारी पदचिंता चेत तदा मा अघे रतिम कुरु इति अस्य उपरि भक्तुकामः अस्मि। भवन्तः सर्वे जानन्ति मनुष्यस्य मनः अतीव चञ्चलं, चञ्चलं हि मनः कृष्णः बलवत्त्रुढम्। गीतायाम् अपि अस्माभिः श्रूयते एकस्मिन्नेव क्षणे मनः बहु दूरं गच्छति, मर्कट इव अत्र तत्र लम्फ प्रदानं करोति, तस्य वेगस्य नियन्त्रणं वायुरिव सुदुष्करम् इति भगवान् श्रीकृष्णो श्रीमद्भगवद्गीतायाम् अर्जुनाय कथयति। अघे पापे कथं रति मनसः सहजाता प्रवृत्तिः इति मनुष्यः यद्यपि न इच्छति तथापि बलात् मनुष्य पापाचरणे अघाचरणे स्वमनः कथं नियजित भवति, मनुष्यस्य मनः कथं नियजितः नियजितं भवति तत्तु अस्माभिः सर्वैः ज्ञातमस्ति। अघे पापे वा नियजितं भवति मनः सदा सर्वदा, तस्य नियन्त्रणं पापात् कथं सम्भविष्यति इति महती जिज्ञासा अर्जुनस्य समीपे महाभारतस्य युद्धक्षेत्रे, कुरुक्षेत्रस्य धर्मक्षेत्रे, श्रीमद्भगवद्गीतायाः अर्जुनः समग्रमानवसमाजस्य प्रतिनिधिः वर्तते। या समस्या अर्जुनस्य समीपे दरीदृश्यते सा सर्वत्र सर्वेषां समीपे अपि सा समस्या आगच्छति, किं कर्तव्यं किम् अकर्तव्यम्। अस्य समाधानम् अस्ति अभ्यास वैराग्यं च, अभ्यासेन तु कौन्तेय वैराग्येण च तत् गृह्यते। तर्हि कीदृशः अभ्यासः अस्माभिः करणीयः? एतदर्थम् अस्माकं पूर्वजाः ऋषयः मुनयः च जपः प्रार्थनादीनाम् आवश्यकतां संसूचयन्ति। एतत्तु कथ्यते जपतः नास्ति पातकम्। जपः इत्यस्य अर्थः अस्ति अभ्यासः, वारं वारम् एकस्य शब्दस्य संस्कृतशब्दस्य उच्चारणं, राम नाम्नः ओङ्कारस्य एवं वारं वारम् अभ्यासः, तत्र निधिध्यासनं च यदा भवति स जपः भवति इति भवन्तः सर्वे जानन्ति। मानसिक उपांशु सश्वरजपेषु मानसिकजपः श्रेष्ठ इति वर्तते इति अपि भवन्तः सर्वे जानन्ति। दस्युरत्नाकरः एतादृशपापी रामनाम्नः उच्चारणं कर्तुम् असमर्थः आसीत्। मरामरा इति जपेन तस्य प्रारब्ध अघस्य पापस्य वा कथं क्षयं सञ्जातं, सः रामशब्दं जपितुं समर्थः सञ्जात इति सर्वे जानन्ति। कथनस्य कश्चित् अवसरः नास्ति, तस्मिन् स तल्लीनः सञ्जात येन तस्य मनः कुत्रापि विचरितुं न समर्थम् अभवत्। राम इति नाम्ना सह राम इव कार्यम् अस्माभिः करणीयं, येन अस्माकं हृदि ईश्वरत्वं दिव्यत्वं च जाग्रतं भविष्यति, अघं पापं च कर्तुं मनः प्रधावितं न भविष्यति। नाम जपेन सह यदि नामतुल्य कार्यं संयुक्तं भविष्यति तर्हि
सम्पूर्णः विश्वस्य कथं कल्याणं भविष्यति, पातकनष्टं च भविष्यति इति भवन्तः सर्वे जानन्ति। रामनामजपेन सह मनुष्यस्य चरित्रं, मनुष्यस्य निष्ठा, मनुष्यस्य उदारता इति प्रत्येकावस्थायाम् एतेषां समन्वयः संरक्षणीयः। गजराजः भगवतनामजपेन कथम् उद्धारं प्राप्तवान् भवन्तः सर्वे जानन्ति। गजस्य एकं पादं मकरः जलमध्यम् आकर्षितवान्, परन्तु अस्माकं हस्तपादं च चत्वारि, पुनः एकसम्मुखप्रदेशः अन्येकपश्चाद्देशः, इत्थं षड् ऋपवः षड् मकरः शत्रव इव कथम् अस्मान् निरन्तरम् आकर्षन्ति तत्तु अनुशीलनेन ज्ञायते। तेषु एकः मकरकामः, द्वितीयः क्रोधः, तृतीयः लोभः, चतुर्थः मदः, पञ्चमः मत्सरम्। एवम् एते षड्रीपवः अस्मान् अघपङ्के, पापपङ्के वा निमज्जयन् उत्पीडयन्ति अहर्निशम्। अतः ईश्वरः नामजपेन साकं यदि वयं सर्वे ईश्वरस्य कार्यं करिष्यामः ईश्वरार्पणबुद्ध्या, तस्य नियमानुसारम् आदेशानुसारम् अग्रे सरिष्यामः, तर्हि अघात् पापात् वा दूरे स्थास्यामः, तर्हि नामजपः सार्थकं भविष्यति इति अहं मन्ये। अतः मुरारी पदचिन्ता चेत् अघे रतिं मा कुरु, पापे रतिं मा कुरु इत्यर्थम् अभ्यासः आवश्यकः। सहसा पापस्य नाशः न भविष्यति। तथैव अस्मिन् गणे अपि वयं संस्कृतसम्भाषणं कुर्मः, तस्य अभ्यासः अपि अस्माभिः करणीयः। संस्कृतभाषायाम् एव मुरारीपदचिन्ताविषये निगदितमस्ति, ओङ्कारं भवतु, रामनाम भवतु, यत्किमपि नाम भवतु, भवन्तः सर्वे जपं कुर्वन्तु, तर्हि संस्कृतभाषायाम् अस्ति। अतः अस्य दिव्यभाषायाः दिव्यतः कथं प्रकटितं भवेत् अस्मिन् अवसरे अस्माभिः चिन्तनीयः, भावप्रकटनीयः, प्रयासः करणीयः इति चिन्तयित्वा अहं विरमामि। मुरारी पदचिन्ता सुनिश्चितं पापनाशकम् अघनाशकं भवतु सर्वेषां कृते इति चिन्तयामि। धन्यवादः। पठत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं, गृहे गृहे च पुनरपि।